प्रभु के चरणों में समर्पित एक पारंपरिक प्रार्थना। त्वमादि देवः पुरुषः पुराणम् त्वमास्य विश्वास्य च परम् निधानम् वेतासि वेद्यं च परम् च धामम् त्वया ततं वेश्मनयन्तरूपम् वायुर्जमोऽग्नि वरुणाशशाङ्क प्रजाप्रतित्वा प्रपितामहश्च नमो नमस्ते अस्तु सहस्रकृत्वा पुनश्च भूयो अपि नमो नमस्ते त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव।